अथ जटायुकृतः श्रीरामस्तोत्रम्। जटायुरुवाच अगणितगुणमप्रमेयमाद्यम् सकलजगत्स्थितिसंयमादिहेतुम् उपरमपरमम् परात्मभूतम् सततमहम् प्रणतोऽस्मि रामचन्द्रम्। निरवधि सुखमिन्दिराकटाक्षम् क्षपितसुरेन्द्रचतुर्मुखादिदुःखम् नरवरमनिशम् नतोऽस्मि रामम्। वरदमहम् वरचापबाणहस्तम् त्रिभुवनकमनीयरूपमीड्यम् रविशतभासुरमीहितप्रदानम् शरणदमनिशम् सुरागमूले कृतनिलयम् रघुनन्दनम् प्रपद्ये। भवविपिनदवाग्निनामधेयम् भवमुखदैवतदैवतम् दयालुम् धनुजपति सहस्रकोटिनाशम् रवितनया सदृशम् हरिम् प्रपद्ये। अविरत भवभावनातिदूरम् भवविमुखैर्मुनिभिः सदैव दृश्यम् भवजलधि सुतारणाग्रिपोतम् शरणमहम् रघुनन्दनम् प्रपद्ये। गिरिशगिरिसुतामनोनिवासम् गिरिवरधारिणमीहिताभिरामम् सुरवरदनुजेन्द्रसेविताङ्घ्रिम् सुरवरदम् रघुनायकम् प्रपद्ये। परधन परदारवर्जितानाम् परगुणभूतिषु तुष्टमानसानाम् परहितनिरतात्मनाम् सुसेव्यम् रघुवरमम्बुजलोचनम् प्रपद्ये। स्मितरुचिरविकासिताननाब्जम् अतिसुलभम् सुरराजनीलनीलम् सितजलरुहचारुनेत्रशोभम् रघुपतिमीश गुरोर्गुरुम् प्रपद्ये। हरिकमलज शम्भुरूपभेदात् त्वमिह विभासि गुणत्रयानुवृत्तः रविरिव जलपूरितोदपात्रेषु अमरपतिस्तुतिपात्रमीश मीडे। रतिपतिशतकोटिसुन्दराङ्गम् शतपथगोचर भावनाविदूरम् यतिपतिहृदये सदा विभातम् रघुपतिमार्तिहरम् प्रभुम् प्रपद्ये। इत्येवम् स्तुवतस्तस्य प्रसन्नो बुद्रघुत्तमः उवाच गच्छ भद्रम् ते मम विष्णोः परम् पदम् शृणोति य इदम् स्तोत्रम् लिखेद्वा नियतः पठेत् स याति मम सारूप्यम् मरणे मत्स्मृतिम् लभेत्। इति राघव भाषितम् तदा श्रुतवान् हर्षसमाकुलो द्विजः रघुनन्दन साम्यमास्थितः प्रययौ ब्रह्म सुपूजितम् पदम् प्रययौ ब्रह्म सुपूजितम् पदम्।